अथ 4अधिकशततमः सर्गः। स तु मोहात्सु संक्रुद्धः कृतान्तबलचोदितः क्रोधसंरक्तनयनो रावणः सूतमब्रवीत् हीनवीर्यमिवाशक्तम् पौरुषेण विवर्जितम् भीरुम् लघुमिवासत्त्वम् विहीनमिव तेजसा विमुक्तमिव मायाभिरस्त्रैरिव बहिष्कृतम् मामवज्ञाय दुर्बुद्धे स्वया बुद्ध्या विचेष्टसे किमर्थम् मामवज्ञाय मच्छन्दमनवेक्ष्य च त्वया शत्रुसमक्षम् मे रथोऽयमपवाहितः त्वयाद्य हि ममानार्य चिरकालमुपार्जितम् यशो वीर्यम् च तेजश्च प्रत्ययश्च विनाशितः शत्रोः प्रख्यातवीर्यस्य रञ्जनीयस्य विक्रमैः पश्यतो युद्धलुब्धोऽहम् कृतः कापुरुषस्त्वया यत्त्वम् कथमिदम् मोहान्न चेद्वहसि दुर्मते सत्योऽयम् प्रतितर्को मे परेण त्वमुपस्कृतः न हि तद्विद्यते कर्म सुहृदो हितकाङ्क्षिणः रिपूणाम् सदृशम् त्वेतद्यत्त्वयैतदनुष्ठितम् निवर्तय रथम् शीघ्रम् यावन्नापैति मे रिपुः यदि वाध्युषितोऽसि त्वम् स्मर्यते यदि मे गुणः एवम् परुषमुक्तस्तु हितबुद्धिरबुद्धिना अब्रवीद्रावणम् सूतो हितम् सानुनयम् वचः न भीतोऽस्मि न मूढोऽस्मि नोपजप्तोऽस्मि शत्रुभिः न प्रमत्तो न निस्नेहो विस्मृता न च सत्क्रिया मया तु हितकामेन यशश्च परिरक्षत स्नेहप्रसन्नमनसा हितमित्यप्रियम् कृतम् नास्मिन्नर्थे महाराज त्वम् माम् प्रियहिते रतम् कश्चिल्लघुरिवाणार्यो दोषतो गन्तुमर्हसि श्रूयताम् प्रतिदास्यामि यन्निमित्तम् मया रथः नदीवेग इवाम्भोभिः संयुगे विनिवर्तितः श्रमम् तवावगच्छामि महतारणकर्मणा न हि ते वीर्यसौमुख्यम् प्रकर्षम् नोपधारये रथोद्वहनखिन्नाश्च भग्ना मे रथवाजिनः दीनाघर्मपरिश्रान्ता गावो वर्षहता इव निमित्तानि च भूयिष्ठम् यानि प्रादुर्भवन्ति नः तेषु तेष्वभिपन्नेषु लक्षयाम्यप्रदक्षिणम् देशकालौ च विज्ञेयौ लक्षणानीङ्गितानि च दैन्यम् हर्षश्च खेदश्च रथिनश्च बलाबलम् स्थलनिम्नानि भूमेश्च समानि विषमाणि च युद्धकालश्च विज्ञेयः परस्यान्तरदर्शनम् उपयानापयाने च स्थानम् प्रत्यपसर्पणम् सर्वमेतद्रथस्थेन ज्ञेयम् रथकुटुम्बिना तव विश्रामहेतोस्तु तथैषाम् रथवाजिनाम् रौद्रम् वर्जयता खेदम् क्षमम् कृतमिदम् मया स्वेच्छया न मया वीररथोऽयमपवाहितः भर्तुः स्नेहपरीतेन मयेदम् यत्कृतम् प्रभो आज्ञापय यथा तत्त्वम् वक्ष्यस्य रिनिषूदन तत्करिष्याम्यहम् वीरगतानृण्येन चेतसा सन्तुष्टस्तेन वाक्येन रावणस्तस्य सारथेः प्रशस्यैनम् बहुविधम् युद्धलुब्धोऽब्रवीदिदम् रथम् शीघ्रमिमम् सूत राघवाभिमुखम् नय नाहत्वा समरे शत्रून्निवर्तिष्यति रावणः एवमुक्त्वा रथस्थस्य रावणो राक्षसेश्वरः ददौ तस्य शुभम् ह्येकम् हस्ताभरणमुत्तमम् श्रुत्वा रावणवाक्यानि सारथिः सन्न्यवर्तत ततो द्रुतम् रावणवाक्यचोदितः प्रचोदयामास हयांस सारथिः स राक्षसेन्द्रस्य ततो महारथः क्षणेन रामस्य रणाग्रतोऽभवत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 4अधिकशततमः सर्गः।